शततमः कच्चित्सर्गः जटिलं क्षीरवसनं प्राञ्जलिं पतितं भवे ददर्श रामो दुर्दर्शं युगान्ते भास्करं यथा कथञ्चिदभिविज्ञाय विवर्णवदनं कृशं भ्रातरं भरतं रामः परिचक्राह बाहुना आघ्राय रामस्तं मूर्ध्नि परिष्वज्य च राघवः अङ्के भरतमारोप्य पर्यपृच्छत् समाहितः क्व नु ते भूत्पिता ता यदरण्यं त्वमागतः न हि त्वं जीवतस्तस्य वनमार्गन्तुमर्हसि चिरस्य बत पश्यामि दूराद् भरतमागतं दुष्प्रति कामरण्येऽस्मिन् किन्तात वनमागतः कच्छिन्नो धरते तात राजा यत्त्वमिहागतः कच्छिन्नदीनः सहसा राजा लोकान्तरं गतः कच्छित्सौम्यनते राज्यं भ्रष्टं बालस्य शाश्वतं कच्छिच्छुश्रूषसे तात पितरं सत्यविक्रमं कच्चिद्दशरथो राजा कुशली सत्यसङ्करः राजसूयाश्वमेधानामाहर्ता धर्मनिश्चितः स कच्चिद् ब्राह्मणो वेदान् धर्मनित्यो महाद्युतिः इक्ष्वाकूणामुपाध्यायो यथावत्तात पूज्यते सा तात कच्चित् कौसल्या सुमित्रा च प्रजावती सुखिनी कच्चिदार्या च देवी नन्दति कैकेयी कच्चिद् विनयसम्पन्नः कुलपुत्रो बहुश्रुतः अनसूयुरनुद्रष्टा सत्कृतस्ते पुरोहितः कच्चिदग्निषु ते युक्तो विधिज्ञो मतिमान् रजः हुतं च होष्यमाणं च काले वेदयते सदा कच्चिद्देवान् पितॄन् भृत्यान् गुरून् पितृसमानपि वृद्धांश्च तातवैद्यांश्च ब्राह्मणांश्चाभिमन्यसे ईश्वस्त्रवरसम्पन्नमर्थशास्त्रविशारदं सुधन्वानमुपाध्यायं कच्चित्त्वं तातमन्यसे कच्चिदात्मसमाशूराः श्रुतवन्तो जितेन्द्रियाः कुलीनाश्चोङ्गितज्ञाश्च कृतास्ते दातमन्त्रिणः मन्त्रे विजयमूलं हि राज्ञां भवति राघवः सुसंवृतो मन्त्रधरैरमात्यैः शास्त्रकोविदैः कच्छिन्निद्रावशन्नैषि कच्छित्काले प्रबुध्यसे कच्छिच्चापररात्रेषु चिन्तयस्यर्थनैपुणं कच्छिन्मन्त्रेशेनैकः कच्छिन्ना बहुभिः सह कच्चित्थे मन्त्रितो मन्त्रो राष्ट्रन्न परिधावति कच्चिदर्थं विनिश्चित्य लघुमूलं महोदयं क्षिप्रमारभसे कर्तुं न दीर्घयसि राघव कच्छित्ते सुकृतेन्येव कृतरूपाणि वा पुनः विदुस्ते सर्वकार्याणि न कर्तव्यानि पार्थिवाः कच्छिन्न तर्कैर्युक्त्या वा ये चाप्यपरिकीर्तिताः त्वया वा तव वामात्यैर्बुध्यते तातमन्त्रितं कच्छित् सहस्रान्मूर्खाणाम् एकमिच्छसि पाण्डितुं पण्डितो ह्यर्थकृच्छेषु कुर्यन्निःश्रेयसं महत् सहस्राण्यपि मूर्खाणां यद्युपास्थे महीपतिः अथवाप्ययुतान्येव नास्ति तेषु सहायता एकोऽप्यमात्यो मेधावी शूरो दक्षो विचक्षणः राजानं राजमात्रं वा प्रापयेन्महतीं श्रियं कच्छिन्मुख्या माहस्त्वेव मध्यमेषु च मध्यमाः जघन्यास्तु जघन्येषु भृत्याः कर्मसु योजिताः अमात्यानुपधातीतान् पितृपैतामहान् शुचीन् श्रेष्ठां श्रेष्ठेषु कच्छित्त्वं नियोजयसि कर्मसु कच्छिन्नोग्रेण दण्डेन वृषमुद्वेजितप्रजं राष्ट्रं तवानुजानन्ति मन्त्रिणः कैकेयीसुता कच्छित्त्वान्नावजानन्ति याचकाः पतितं यथा उग्रप्रतिगृहीतारं कामयानमिव स्त्रियः उपायकुशलं वैद्यं भृत्यं सन्दूषणे रतं शूरमैश्वर्यकामं च यो न हन्ति स बध्यते कच्चित् दृष्ट्यश्च शूरश्च मतिमान् धृतिमान् शुचिः कुलीनश्चानुरक्तश्च दक्षः सेनापतिः कतः बलवन्तश्च कच्चित्ते मुख्या युद्धविशारदाः दृष्टापदाना विक्रान्तास्त्वया सत्कृत्यमानिताः क्वचित् बलस्य भक्तं च चेतनं च यथोचितं सम्प्राप्तकालं दातव्यं ददासि न विलम्बसे कालातिक्रमणाच्छैव भक्तवेतनयोर्भृताः भर्तः कुप्यन्ति दुष्यन्ति सोऽनर्थः सुमहान् स्मृतः कच्चित् सर्वेऽनुरक्तास्त्वां कुलपुत्राः प्रधानतः कच्चित् प्राणांस्तवार्थेषु सन्त्यजन्ति समाहिताः
कच्चिज्जानपदो विद्वान् दक्षिणः प्रतिभानवान् यथोक्तवादिदूतस्ते कृतो भरतपण्डितः कच्चिदष्टादशान्येषु स्वपक्षे दशपञ्च च त्रिभिस्तिरभिविज्ञातैर्वेत्सितीर्थानि चारणैः कच्चिद् व्यपास्तानाहितान् प्रतियातां च सर्वदा दुर्बलानवज्ञाय वर्तसे रिपुसूदना कच्छिन्नलोकायतिकान् ब्राह्मणांस्तात सेवसे अनर्थकुशला ह्येते बालाः पण्डितमानिनः धर्मशास्त्रेषु मुख्येषु विद्यमानेषु दुर्बुधाः बुद्धिमान् वीक्षिकीं प्राप्य निरर्थं प्रवदन्ति ते वीरैरध्युषितां पूर्वमस्माकं तातपूर्वकैः सत्यनामां दृढद्वारां हस्त्यश्वरथसङ्कुलां ब्राह्मणैः क्षत्रियैर्वैश्यैः स्वकर्मनिरतैः सदा जितेन्द्रियैर्महोत्साहैर्वृतामार्यैः सहस्रशः प्रासादैर्विविधाकारैर्वृतां वैद्यजनाकुलां कच्चित् समुदितां स्फीतामयोध्यां परिरक्षसि कच्चिच्चैत्यशतैर्जुष्टः सुनिविष्टजनाकुलः देवस्थानैः प्रपाभिश्च तटाकैश्चोपशोभितः प्रहृष्टनरनारीकः समाजोत्सवशोभितः सुकृष्टसीमा पशुमान् हिंसाभिरभिवर्जितः अदेवमातृको रम्यः श्वापदैः परिवर्जितः परित्यक्तो भवैः सर्वैः कानिभिश्चोपशोभितः विवर्जितो नरैः पापैर्मम पूर्वैः सुरक्षितः कच्चिज्जनपदस्फीतः सुखं वसति राघव कच्चित्ते दयिताः सर्वे कृषिगो रक्षजीविनः वार्तायां संश्रितस्तात लोको हि सुखमेधते तेषां गुप्तपरिहारैः कच्चित्ते भरणं कृतं रक्ष्या हि राज्ञा धर्मेण सर्वे विषयवासिनः कच्चित् स्त्रियः सान्त्वेषे कच्चित्ताश्च सुरक्षिताः कच्चिन्न श्रद्धधास्यायां कच्चित् गुह्यन्न भाषसे कच्चिन्नागवनं गुप्तं कच्चित्ते सन्ति धेनुकाः कच्चिन्न गणिकाश्वानां कुञ्जराणां च तृप्यसि कच्चिद्दर्शेसे नित्यं मनुष्याणां भूषितम् उत्थायोत्थाय पूर्वाह्णे राजपुत्रमहापथे कच्छिन्न सर्वे कर्मान्ताः प्रत्यक्षास्ते विशङ्कया सर्वे वा पुनरुत्सृष्टा मध्यमेवात्र कारणं कच्चित् सर्वाणि दुर्गाणि धनधान्यायुधोदकैः यन्त्रैश्च परिपूर्णानि तथा शिल्पिधनुर्धरैः आयस्थे विपुलः कच्चित् कच्चिदल्पतरो व्ययः अपात्रेषु न ते कच्चित् कोशो गच्छति राघव देवतार्थेन पितृर्थे ब्राह्मणाभ्यागतेषु च योधेषु मित्रवर्गेषु कच्चिद् गच्छति ते व्ययः कच्चिदार्यो विशुद्धात्मा क्षारितश्चोरकर्मणा अदृष्टशस्त्रकुशलैः न लोभाद्वध्यते शुचिः गृहीतश्चैव पृष्टश्च काले दृष्टः स कारणः कच्छिन्नमुच्यते चोरो धनलोभान्नरषभा व्यसने कच्चिदाड्यस्य दुर्गतस्य च राघव अर्थे विरागाः पश्यन्ति तवामाथ्या बहुश्रुताः यानि मिथ्याभिशस्तानां पतन्यश्रूणि राघव तानि पुत्रपशून् घ्नन्ति प्रीत्यर्थमनुशासतः कच्चिद् वृद्धांश्च बालांश्च वैद्यमुख्यांश्च राघव दानेन मनसा वाचा त्रिभिरेतैर्बुभूषसे कच्चिद् गुरूंश्च वृद्धांश्च तापसान् देवतातिथीन् चैत्यांश्च सर्वान् सिद्धार्थान् ब्राह्मणांश्च नवस्यसि कच्चिदर्थेन वा धर्ममर्थं धर्मेण वा पुनः उभौ वा प्रीतिलोभेन कामेन च न बाधसे कच्चिदर्थं च धर्मं च कामं च जयतां वर विभज्य काले कालज्ञ सर्वान् वरदसेवसे कच्चित्ते ब्राह्मणाः शर्म सर्वशास्त्रार्थको विदाः आशंसन्ते महाप्राज्ञा पौरुजानपदैः सह नास्तिक्यमनृतं क्रोधं प्रमादं दीर्घसूत्रताम् अदर्शनं ज्ञानमतामालस्यं पञ्चवृत्तिताम् एकचिन्तनमर्थानामनर्थज्ञैश्च मन्त्रणं निश्चितानामनारम्भं मन्त्रस्य परिरक्षणं मङ्गलस्य प्रयोगं च प्रत्युत्थानं च सर्वतः कच्चित्त्वं वज्र यस्येतान् राजदोषांश्चतुर्दश
दश पञ्च चतुर्वर्गान् सप्तवर्गां च तत्त्वतः अष्टवर्गं त्रिवर्गं च विद्यास्त्रिस्तश्च राघव इन्द्रियाणां जयं बुद्ध्वा षाट्कुण्यं दैवमानुषं कृत्यं विंशतिवर्गं च तथा प्रकृतिमण्डलं यात्रादण्डविधानं च द्वियोनि सन्धिविग्रहौ कच्चिद्देतान् महाप्राज्ञा यथा वदनुमन्यसे मन्त्रिभिस्त्वं यथोदिष्टैश्चतुर्भिर्त्रिभिरेव वा कच्चित् समस्तैर्व्यस्तैर्वा मन्त्रं मन्त्रेसे मिथः कच्चित्ते सफला वेदा कच्चित्ते सफला क्रियाः कच्चित्ते सफलादारा कच्चित्ते सफलं श्रुतं कच्चिदेवैष ते बुद्धिः यथोक्ता मम राघव आयुष्या च यशस्या च धर्मकामार्थसंहिता यां वृत्तिं वर्तते तातो याञ्चनः प्रपितामहः तां वृत्तिं वर्तसे कच्चिद् या च सत्पथघा शुभा कच्चित् स्वादुकृतं भोज्यमेको नाश्नासि राघव कच्चिदाशं समानेभ्यो मित्रेभ्यः सम्प्रयच्छसि राजा तु धर्मेण हि पालयित्वा महामतिर्दण्डधरः प्रजानाम् अवाप्य कृत्स्नां वसुधां यथा वदिशश्च्युतः स्वर्गमुपैति विद्वान् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे कच्चित्सर्गो नाम शततमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।